ओम विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। गतपाठे अस्माभिः यद्यत् पठितं तद् एकवारं स्मरामः। गतपाठे तावत् अस्माभिः ठक्छसोश्च इति वार्तिके आरब्धस्य सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इति वार्तिकस्य कश्चन विशिष्टः विचारः कृतः। नाम पूर्वस्य एव इदं पुंवद्भावकार्यं भवति, तत्र भस्त्रैषाजाज्ञाद्वा स्वानैपूर्वाणामपि इत्यत्र एषाद्वा इत्यादीनाम् इत्त्वविधानं ज्ञापकं भवति। अन्यथा तत्रापि सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इत्यनेन पुंवद्भावे सति इत्त्वविधानं व्यर्थं स्यात् टापः निवृत्तित्वात्। तत्र च तर्हि अकचि सति अपि च एकशेषवृत्तौ नाम तत्र अकच् इति तद्धितवृत्तिः अस्ति, एकशेषः अपि वृत्तिः अस्ति, अतः तत्र पुंवद्भावः न भवति एकस्मिन्नेव पदे। सर्विका सर्वाः इत्यादिषु सः विचारः अस्माभिः सूक्ष्मतया कृतः। ततः परं पुंवद्भावविधायकं वाक्यम् असाम अनाधिकरण्ये सत्यपि पुंवद्भावः भवतु तदर्थं कुक्कुट्यादिना मण्डादिषु इत्यनेन वार्तिकेन कुक्कुट्याः अंडं कुक्कुटांडं, मृग्याः पदं मृगपदं, मृग्याः क्षीरं मृगक्षीरं, काक्याः शावः काकशावः इत्यादीनि उदाहरणानि तत्र अस्माभिः दृष्टानि। इदानीं वयं तत्र पुंवद्भावस्य एव पुंवद्भावविधायकम् अग्रे अन्यत् एकं सूत्रं पठिष्यामः। तच्च सूत्रम् इत्थं भवति, क्यङ्मानिनोश्च इति। क्यङ्मानिनोश्च इति सूत्रं किं वदति इति चेत् तस्य आदौ पदच्छेदः द्रष्टव्यः। क्यञ्च मानिञ्च किल, क्यञ्च मानिञ्च क्यङ्मानिनौ इति तयोः क्यङ्मानिनोः एवं रीत्या तत्र विग्रहः क्रियते। सप्तमी विभक्तेः तद् द्विवचनं भवति। इतरेतरयोगद्वन्द्वः तत्र भवति। इतरेतरयोगद्वन्द्वात् सप्तमी विभक्तिः भवति, तस्य द्विवचनं भवति। तस्मिन् इति निर्दिष्टे पूर्वस्य इति या परिभाषा, सा परिभाषा अत्र उपतिष्ठते। नाम क्यं कश्चन प्रत्ययः वर्तते, मानिन् इत्यपि तत्र मन्धातोः णिनि प्रत्ययद्वारा सिद्ध्यति सः अपि शब्दः। कथं सिद्ध्यति तद् उदाहरणेषु स्पष्टः विषयः भविष्यति। अतः तयोः परतः पुंवत् नाम पुंवद्भावः भवति इत्यर्थः। कथयति व्याख्याता एतयोरिति। नाम क्यङि मानिनि च उत्तरपदे परतः, उत्तरपदे इत्यपि आयाति खलु, यतोहि पुंवद्भावप्रकरणमिदम् अलुगुत्तरपदे इत्यत्र अलुगुत्तरपदे इति यत् पठितं तस्य अधिकारे अन्तर्भवति इत्यर्थः। एवं किल। अतः तत्र उत्तरपदपरकत्वम् अपेक्षितं भवतु। तत्र उदाह्रियते किम्, एनीवाचरति एतायते इति इत्युदाहरणं दीयते। कथं तस्य सिद्धिः इति चेत् कथयति एता चित्रवर्णा, एता चित्रवर्णा भवति। नाम यस्यां
बहवः वर्णाः चित्राः वर्णाः भवन्ति। तद् अस्माभिः वर्णादनुदात्तातोपधात्तोनः इत्यत्रापि पठितः अस्ति। अस्य शब्दस्य विचारः तत्र कृतः वर्तते। एत अपि च रोहित इत्यनयोः भवतु। तत्र कोशप्रामाण्यं दर्शयति किम्? चित्रं किर्मीरकल्माष शबलैताश्च कर्बुरे इति। एते वर्णाः, एते शब्दाः कर्बुरार्थे उपयुज्यन्ते, नाम तदेव चित्रे चित्रवर्णार्थे उपयुज्यन्ते। तत्र एतशब्दोऽपि वर्तते अकारान्तः। इत्यमरः इति कोशकारः कथयति इत्यर्थः। तत्र कथयति एतशब्दः श्वेतपर्यायः इति याज्ञिकाः एतं शब्दं श्वेतपर्यायं मन्वते। श्वेतवर्णपर्यायः भवति एतशब्दः इति तेषां मते। अस्तु, अग्रे उच्यते वर्णादनुदात्तातोपधातोनः इति ङीप् नकारश्च स्त्रीप्रत्ययप्रकरणे अस्माभिः पठितमासीत् इदं सूत्रम्। अतः एत इत्यस्मात् ङीप् अपि भवति, एत इत्यत्र विद्यमानः यः तकारः वर्तते तस्य नकारोऽपि भवति। एन ईभत्वात् अकारलोपः एनि, सुहल्ङ्ग्यादिना लोपः एनि इति सिद्ध्यति स्त्रीलिङ्गे। पुल्लिङ्गे तु एतः इत्येव भवति। नपुंसकलिङ्गे एतम् इति वक्तुं शक्यते। तत्र कथयति अग्रे उपमानादाचारे इत्यनुवर्तमाने। एतावता एनि इति साधितं, तद् बुद्धौ स्थापयन्तु। अग्रे तत्र कश्चन विषयः आरभ्यते। उपमानादाचारे इत्यनुवर्तमाने, एतस्य अनुवृत्तौ कर्तुः क्यङ्सलोपश्च तत्र तृतीयाध्याये इति एनि शब्दात् क्यङि, एनि शब्दात् क्यङ् प्रत्ययः विधीयते खलु। अतः तत्र स्थितिः जायते एनि य खलु। अयम् अर्थः तदेव, अयम् प्रत्ययः तदेव एनि इव आचरति। उपमानादाचारे इति इत्यनेन सः अर्थः लभ्यते। तस्य अनुवृत्ति अत्रापि भवति, अनुवृत्तिः अत्रापि, अनुवर्तनम् अत्रापि भवति। क्व कर्तुः क्यङ्सलोपश्च इति। अतः मूले तस्य विग्रहः एवं कृतः, किम् एनि इव आचरति एतायते इति। अतः एनि शब्दात् क्यङ् प्रत्ययः भवति। एनि क्यङ्, एनि य पुंवत्वे, पुंवद्भावः भवति केन? क्यङ्मानिनोश्च। यतः क्यङ् इति प्रत्ययः परतः वर्तते, अतः कस्य एनि इत्यस्य पुंवद्भावः भवति। पुंवद्भावः यदि भवति तदा कथयति पुंवत्वे ङीप्नत्वयोः, ङीप्नत्वयोर्निवृत्तौ, ङीपः अपि च तकारस्य स्थाने विहितः यः नकारः तस्यापि निवृत्तिः भवति। यतः स्त्री तत्र सति स्त्रीलिङ्गे एव, नाम स्त्रियामेव तत्र तकारस्य नकारः भवति। स्त्रीप्रत्यय विधायकः, स्त्रीलिङ्गविधायकः प्रत्ययः एव न यदि स्थितः पुंवद्भावत्वेन, तर्हि तकारस्य नकारोऽपि न भवति। अथवा स्त्रीलिङ्गत्वम् एव तस्य शब्दस्य न स्थितं, तर्हि तस्य पुल्लिङ्गत्वम् अपि न भवति इत्यर्थः। तस्य नकारः, तकारस्य नकारोऽपि न भवति इत्यर्थः। अस्तु, का स्थितिः लब्धा? एत य इत्यवस्थायाम् अकृतुसार्वधातुकयोर्दीर्घः इति इत्यनेन एत इत्यत्र तकारोत्तरवर्तीयः अकारः अस्ति तस्य दीर्घः क्रियते। एताय इति लभ्यते। एताय इत्यस्य सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञा भवति। ततः लट् ता शप् गुणः इत्यादि सर्वं विधानम् इत्यादि विधानेन एतायते इति प्रयोगः सिद्ध्यति। तत्र आत्मनेपदत्वं क्यङः ङित्वात् भवति।
अनुदात्तं यत आत्मनेपदम् इति अनुशासनात् तदपि वयम् अग्रे पठिष्यामः विस्तरेण। अस्तु, तर्हि इति रूपं भवति किम् एतायते एवं खलु। तर्हि क्यङि परतः इदम् उदाहरणम् अस्माभिः एकमिदम् उदाहरणं दृष्टम्। अपरम् उदाहरति किम् श्येनीवाचरति श्येतायते इति। तत्र श्येतशब्दः श्वेतपर्यायः किल। अतः श्वेतपर्यायः श्येत इति शब्दः। कुतः तत्र कथयति अग्रे शुक्ल शुभ्र शुचिश्वेत विशद श्येत पाण्डुराः इत्यमरः नाम इति कोशबलात् इत्यर्थः। कथयति क्यङादिपूर्वत् नाम उपमानादाचारे इत्यस्य अनुवृत्तौ कर्तुः क्यङ्सलोपश्च इति यथा गत उदाहरणे क्यङा तत्र रामधातुः निर्मितः तद्वत् प्रकृतेऽपि श्येतय अकृसार्धातुकयोर् दीर्घः इत्यनेन दीर्घः श्येताय तत्र श्येत इति तु पश्चात् भविष्यति। आदौ तु स्त्रीलिङ्गस्थः एव तत्र स्त्रीलिङ्गस्थमेव प्रातिपदिकं तत्र उपयुञ्ज्महे। तत्र श्येन इति प्रातिपदिकं भवति। अतः श्येन अ इति भवति, श्येन य इति भवति। अतः श्येन य इति अवस्थायां क्षन्तव्यः श्येनी य इति भवति। श्येनी य इति अवस्थायां तत्र पुंवद्भावः भवति। पुंवद्भावे सति तत्र ईकारोऽपि गच्छति, ङीपपि गच्छति, अपि च तत्र एतेन वर्णादनुदात्तातोपधात्तो नः इत्यनेन कृतः नकारस्य तकारोऽपि गच्छति। तत्सर्वं पूर्ववत् भवति इत्यर्थः खलु। साक्षात् यथा अस्माभिः एतायते इति निर्मितं तद्वदेव श्वेतायते इति रूपं भवति इति कथयितुं व्याख्यात्रा उक्तं क्यङादिपूर्ववत्। नाम क्यङादिपुंवद्भाव इत्यादिकं सर्वं तकारस्य निवृत्तिः ङीपः निवृत्तिः इति सर्वमपि गते उदाहरणे यथा चिन्तितं तद्वत् प्रकृते अपि भवति इत्यर्थः। एवं खलु। आम्, तर्हि एतायते श्येतायते इति रूपद्वयं सिद्धम्। इदानीम् अग्रे कश्चन विचारः अत्र अस्ति। कथयति किम् ननु स्त्रियाः पुंवद्भाषितपुंसकादनूं समानाधिकरणे इत्येव मानिनी इत्युत्तरपदे परतः पुंवत्वसिद्धेः मानिन् ग्रहणं किमर्थम्। इदानीम् अस्माभिः क्यङः तु उदाहरणद्वयं दृष्टम्। एतायते श्येतायते इति। इदानीं मानिन् परतः उदाहरणं खलु द्रष्टव्यं वर्तते। अतः तत्र कश्चन विचारः उच्यते। स च विचारः नाम अवतरणिकायाम् अयं विचारः अवधानेन अवधारणीयः। ततः तत्र अग्रे किं कथयितुम् इच्छति ग्रन्थकारः इति विषयः स्फुटः भविष्यति। आम्, किम् इति चेत् किं कथयति नाम तत्र मानिनी उत्तरपदे परतः नाम मानिनी इति उत्तरपदं यदा परतः भवति तदा स्त्रियाः पुंवत् इत्यनेनैव खलु पुंवद्भावः सिद्ध्यति। तर्हि पृथक् तत्र मानिन ग्रहणं किमर्थं कर्तव्यं क्व सूत्रे क्यङ्मानिनोश्च इति। एवं खलु। किमर्थम् इत्याशङ्क्य मानिनग्रहणम् असमानाधिकरणार्थम्। यथा कुक्कुट्यादिनामण्डादिषु इत्यत्र असामानाधिकरण्ये सत्यपि पुंवद्भावः कुक्कुट्यादीनां जातः तद्वत् प्रकृतेऽपि मानिन शब्दे परतः स्त्रीलिङ्गस्थमानिन शब्द परतः तत्र पुंवद्भावः असामानाधिकरण्ये गम्यमाने अपि भवतु
मानिन ग्रहणम असामानाधिकरणार्थम अस्त्रीलिंगार्थं च नाम परतः तत्र पुंवद्भावशदित्यनेन किमुक्तं नाम स्त्रियाम् एव परतः नाम स्त्रीलिङ्गस्थमेव पदं परतः भवतु इति। परन्तु प्रकृते तु असामानाधिकरणे सत्यपि मानिन् शब्दे परतः मानिनी इति शब्दे परतः पुंवद्भावः भविष्यति। अपि च परतः मानिन् इति शब्दस्य स्त्रीलिङ्गमेव नापेक्षितं नाम उत्तरपदं स्त्रीलिङ्गे एव भवतु इति नास्ति। तत्र तत्सः शब्दः पुल्लिङ्गे अपि भवितुम् अर्हति इति विषयद्वयं ध्वनयितुम् अथवा अत्र परिस्थितिद्वये अपि पुंवद्भावार्थं तत्र मानिन ग्रहणं सूत्रे कृतं वर्तते। यदि मानिन् इत्यनेन स्त्रीलिङ्गस्थं एव पदं परतः भवतु अपि च तत्र समानाधिकरणे सत्येव एषापि व्यवस्था स्यात् तर्हि तु अयम् आरम्भः नाम मानिन् विषयः व्यर्थः खलु स्यात्। कुतः स्त्रियाः पुंवत् इत्यनेनैव सिद्ध्यति। अतः प्रयोजनद्वयं मनसि निधाय इदानीम् अग्रिम उदाहरणद्वयम् अस्माभिः साधनीयं वर्तते। तत्प्रयोजनद्वयं किमिति चेत् असामानाधिकरणे सत्यपि मानिनी इति शब्दे परतः तत्र पुंवद्भावः भविष्यति। किञ्च परतः मानिन् इति पुल्लिङ्गे विद्यमाने शब्दे अपि परतः नाम उत्तरपदे सत्यपि तत्र पुंवद्भावः भविष्यति इति तद् उदाहरणद्वयम् अस्माभिः द्रष्टव्यं वर्तते। एवं खलु तत्र कथयति अग्रे किम् उक्तवान् इति अभिप्रेत्य व्याख्यायां पश्यन्तु। मानिन् ग्रहणम् असमानाधिकरणार्थम् अस्त्रीलिङ्गार्थं च इति अभिप्रेत्य असमानाधिकरणे परे तावदुदाहरति। असमानाधिकरणे परतः उदाहरति किम् स्वभिन्नाम् इति कथयति। किम् स्वभिन्नां काञ्चित् दर्शनीयां मन्यते। दर्शनीयमानीनी इत्यत्र अस्ति असमानाधिकरण्यम्। स्वभिन्नां दर्शनीयां मन्यते तत्र मन्यते काचित् मन्यते या मानिनी अस्ति। परन्तु कां मन्यते सा अस्ति काचित् अन्या दर्शनीया तां दर्शनीयां मन्यते। अतः असामानाधिकरण्यत्वं जातं खलु। दर्शनीयाम् इति कर्मत्वं वर्तते द्वितीया वर्तते मानिनी इत्यत्र प्रथमा वर्तते। अतः एतद् असामानाधिकरण्यस्थितौ अपि तत्र पुंवद्भावः ज्ञातव्यः इत्यर्थः। अस्तु कथं तत्र अग्रे प्रक्रिया अस्ति तद् द्रष्टव्यं वर्तते। किं कथयति दर्शनीयमानिनी दर्शनीयाम् इति द्वितीयान्ते उपपदे यतः विग्रहः एव तथा कृतः। स्वभिन्नां काञ्चित् दर्शनीयां मन्यते इति तर्हि दर्शनीयाम् इति द्वितीयान्ते उपपदे सुप्यजातौ णिनिस्ताच्छील्ये इत्यनुवृत्तौ मनः इति एकं सूत्रं वर्तते येन णिनि इति प्रत्ययः विधीयते। मन् धातोः णिनि प्रत्ययः खलु कस्मिन् उपपदे दर्शनीयाम् इति कर्मणि उपपदे तर्हि तत्र णिनि इति प्रत्ययः भवति। सुपजातु णिनिस्ताच्छील्ये इत्यस्मिन् अर्थे तत्सर्वं विस्तरेण अस्माभिः कृत् प्रकरणे पठिष्यते। अस्तु उपपदमतिङ् इत्यनेन उपपदसमासः भवति कस्यां स्थितौ दर्शनीया मन् णिनिः णिनिः इत्यस्य किम् अवशिष्यते इन् इति अवशिष्यते। एवं खलु अतः तत्र तदेव सुब् लुक् नाम सुपां लुक् भवति। तर्हि किम् आयाति सुब् लुकि सति तत्र दर्शनीया मन्
इन कस्य अवशिष्टः णिनेः अवशिष्टः स च णित् णित् अस्ति इति कृत्वा अतोपधायाः इत्यनेन मन् इति धातोः प्रकृते मन् धातुः चुरादिस्थः गृह्यते मन् इति धातोः मकारोत्तरवर्ती यः अकारः अस्ति तस्य दीर्घः भवति मानिन् इति आयाति तर्हि का स्थितिः जाता दर्शनीया मानिन् इति स्थितिः जाता तर्हि प्रकृते पश्यन्तु मानिन् इति तु उपपद नाम तत् उपपदसमासः अपि कृतः साक्षात् तद्वदेव यथा कुम्भं करोति इति कुम्भकारः दर्शनीयां मन्यते इति दर्शनीयमानिनी स्त्रीलिङ्गे प्रयोगः भवति इत्यर्थः भवतु तर्हि प्रकृते तत्र मानिन् इति सिद्ध्यति खलु तत्र स्त्रीलिङ्गे सति तत्र नान्तलक्षण ङीप आगमिष्यति अग्रे वदिष्यति रुन्नेभ्यो ङीप् इत्यनेन मानिनी इति साधयिष्यते भवतु तत्र कथयति पूर्वं तां पङ्क्तौ एव भवन्तु असमानाधिकरणे अपि कुतः असमानाधिकरण्यत्वं यथा पूर्वपदं तत्र कर्मपदम् अस्ति खलु अतः मानिन् शब्दे उत्तरपदे परे इदानीं परतः मानिन् इति शब्दः यः साधितः वर्तते तावता तद् उत्तरपदत्वं भजते अनेन पुंवत्वी कस्यां स्थितौ स्मः दर्शनीया मानिन् इत्यस्यां स्थितौ स्मः अनेन पुंवत्वे अनेन केन क्यं मानिनोश्च इत्यनेन पुंवत्वं विधीयते पुंवत्वे टापः निवृत्तौ क्व दर्शनीया इत्यत्र स्त्रीलिङ्गे यत्पदं वर्तते तस्य टापः निवृत्तिः जायते रुन्नेभ्यो ङीप् इति ङीपि नाम दर्शनीय मानिन् इति नकारान्तत्वात् ङीप् भवति दर्शनीय मानिन् ई दर्शनीय मानिनीति रूपम् इति एवं खलु अतः प्रकृते यद्रूपम् अस्माभिः साधितं दर्शनीयमानिनी इत्यत्र असमानाधिकरण्यं वर्तते उत्तरपदं तु सत्यं स्त्रीलिङ्गस्थं लभ्यते नान्तलक्षणं ङीपं विधाय स्त्रीलिङ्गस्थम् उत्तरपदं प्रकृते लभ्यते परन्तु सामानाधिकरण्यम् अत्र न वर्तते उपपदसमासप्रसङ्गः एषः अथ तत्र पूर्वपदं यद् वर्तते तत्पदं तु कर्मपदं वर्तते उत्तरपदं तु कर्तृत्वं भजते अतः प्रकृते असामानाधिकरणे सत्यपि पुंवद्भावः भवतु इति अयम् आरम्भः कृतः वर्तते अतः तत्र अन्यां काञ्चित् नाम स्वभिन्नां काञ्चित् दर्शनीयां मन्यते इति अर्थः भवति कस्य दर्शनीयमानिनी इत्यस्य अग्रे कथयति या तु आत्मानमेव दर्शनीयां मन्यते न तु अन्यां काञ्चित् खलु तस्याः दर्शनीयायाः स्त्रियाः पुंवत् इत्येव पुंवत्वं सिद्धम् इति ध्वनयितुं स्वभिन्नाम् इत्युक्तम् क्व मूले केन दीक्षितेन स्वभिन्नां काञ्चित् दर्शनीयाम् इति यत्र तु आत्मानमेव किं मानिनीं मन्यते तदेव आत्मानमेव दर्शनीयां मन्यते या तत्र सामानाधिकरण्यमेव वर्तते यतः सा अन्यां काञ्चित् दर्शनीयां न मन्यते किन्तु आत्मानमेव दर्शनीयां मन्यते अतः तत्र स्त्रियाः पुंवद्भाषते इत्यनेनैव पुंवत्वं सिद्ध्यति इति प्रतिपाद्यते एवं खलु परन्तु आत्मानमेव दर्शनीयां मन्यते इत्यत्र विग्रहः कथं स्थापनीयः दर्शनीया तत्र दर्शनीयाम् इत्यस्य कर्मत्वमेव स्वीकर्तव्यं किल तर्हि तत्रापि दर्शनीयाम् इति कर्मत्वे सति मानिनी इति तत्र कर्तृत्वे प्रथमायां सत्यां आत्मानं दर्शनीयां मन्यते मन्यते इति न मनधातोः पूर्ववदेव मानिनीति रूपं साधयिष्यते किं तत्र असामानाधिकरण्यायाति इति वा इति चेत् सत्यं विभक्तिभेदः एव सामानाधिकरण्यं ज्ञापयति इति नास्ति तत्र अस्माभिः सामानाधिकरण्यस्य इत्यस्य विस्तरेण सूक्ष्मतया च कश्चन अर्थः प्राक्तनप्रकरणे दृष्टः वर्तते
पूर्वकालिक सर्वजगत पुराण नव पूर्वकालिक सर्वजगत पुराण नवकेवलाः समानाधिकरणे इत्यत्र ततः आरभ्य वयं पठन्तः स्मः। एकपदार्थवृत्तित्वं सामानाधिकरण्यत्वं भवति। प्रकृते आत्मानं खलु दर्शनीयां सा मन्यते, दर्शनीया का सा एव वर्तते, मन्यते का सा एव आत्मानं मन्यते। अतः पदार्थद्वयस्यापि अतः शब्दद्वयस्यापि प्रकृते एकपदार्थत्ववृत्तित्वमेव अस्ति इति कृत्वा सामानाधिकरण्यं प्रकृते भवति। अतः सामानाधिकरण्ये सति तत्र स्त्रियाः पुंवद्भाषित इत्यनेन एव पुंवद्भावः सिद्ध्यति इत्यर्थः। एवं खलु। अतः परन्तु स्वभिन्नां काञ्चित् दर्शनीयां मन्यते इत्यत्र तु असामानाधिकरण्यं वर्तते। कुतः दर्शनीयां यां मन्यते सा काचित् अन्या या मन्यते सा तु एषा या मन्यमाना वर्तते सा। अस्तु, तर्हि एवं रीत्या भेदः तत्र अवगन्तव्यः। अतः असामानाधिकरण्ये मानिनी इति शब्दे परतः पुंवद्भावार्थं प्रकृतिमानिन् इति ग्रहणं कृतम्। यदि असामानाधिकरण्यं न अपि तु सामानाधिकरण्यमेव विवक्षितं स्यात् तर्हि तु मानिन् ग्रहणं व्यर्थमेव स्यात्। व्यर्थं सत् मानिन् ग्रहणं तद् एतं सिद्धान्तं ज्ञापयति यत् असामानाधिकरण्ये अपि तत्र पुंवद्भावः भवति। न केवले असामानाधिकरण्ये गम्यमाने अपि तु तत्र पुंलिङ्गे मानि इति शब्दे परतः अपि तत्र पुंवद्भावः भवति इत्यर्थः। तस्य उदाहरणम् अग्रे द्रक्ष्यते अग्रे। परन्तु अस्मिन् विचारविषये किमपि कथयति। एकस्याः एव दर्शनीयायाः नाम तदेव आत्मानमेव दर्शनीयां मन्यते इत्यत्र एकस्याः एव दर्शनीयायाः मनधात्वर्थं प्रति कर्मकर्तृत्वसम्भवेऽपि तदेव नाम सामानाधिकरण्यं कथम् अस्ति यः विषयः अधुनैव मया उक्तः सः विषयः अत्रापि उच्यमानः वर्तते। एकस्याः एव दर्शनीयायाः मनधात्वर्थं प्रति कर्मकर्तृत्वसम्भवेऽपि नाम एकं पदम् अत्र कर्मपदं भवत्येव। किं यदि आत्मानम् अपि दर्शनीयां सा मन्यते तर्हि दर्शनीया इति कर्मपदं भवत्येव खलु। अतः कर्मकर्तृत्वसम्भवेऽपि अपि च मानिनी इति कर्तृपदं भवत्येव खलु। अतः तत्सम्भवेऽपि वास्तवाभेदेन नाम भेदः नास्ति खलु। दर्शनीया अपि सैव अस्ति, मन्यते अपि सा एव। वास्तवाभेदेन मानिनी शब्द सामानाधिकरण्य सत्वादिति भावः अपि च तदेव एकपदार्थवृत्तित्वं सामानाधिकरण्यत्वम् इत्यपि यद् अस्माभिः पठितं तस्य एव इदं प्रपञ्चं, तस्य एव इदं व्याख्यानं प्रकृते क्रियमाणं वर्तते। अतः तत्र विभक्तिभेदेन सर्वात्मना अथवा विभक्तिसाम्येन अथवा विभक्तिभेदेन सर्वात्मना तत्र सामानाधिकरण्यस्य असामानाधिकरण्यस्य वा निर्णयः न कर्तव्यः। तत्र जागरूकतया भाव्यं सामानाधिकरण्यस्य अवगमने। अतः प्रकृते पश्यन्तु, दर्शनीयाम् इत्यत्र द्वितीया अस्ति, मानिनी इत्यत्र प्रथमा भवति। अतः सामानाधिकरण्यत्वं नास्ति इति न शङ्कनीयं। कुतः? यतः एकपदार्थवृत्तित्वं सामानाधिकरण्यत्वं भवति इति प्रपञ्चितत्वात्। प्रकृते च तस्य एव लक्षणस्य तद् सरलतया सामानाधिकरण्यस्य प्रतिपादितत्वात्। एवं खलु। अतः एतादृशान् सर्वान् भेदान् मनसि संस्थाप्य तत्र विचारः कर्तव्यः। एते विषयाः अवगन्तुं शक्यन्ते। कुतः? यतः अस्माभिः पूर्वं पठितम् अस्ति, सामानाधिकरण्यविषये चर्चा कृता वर्तते। भवतु, तत्र कथयति, अथ अस्त्रीलिङ्गे उत्तरपदे उदाहरति इति। इदानीम् उत्तरपदं यदा स्त्रीलिङ्गत्वं भजते तदा उदाह्रियते। किम्? दर्शनीयामिति मूले पश्यन्तु किमुक्तम्। दर्शनीयां स्त्रियं मन्यते, दर्शनीयमानी चैत्रः। तत्र कथयति स्त्रियम् इत्यनन्तरम् आत्मानम् इति शेषः इति। आत्मानम् इति योजनीयम्। दर्शनीयां स्त्रियम् आत्मानं मन्यते।
कः मन्यते? चैत्रः मन्यते। नाम अहं तु दर्शनीया काचित् स्त्री वर्तते। तत्र क्वचित् अभिनयादिषु वा अथवा कस्मिंश्चित् प्रसङ्गे वा एवं भवितुम् अर्हति। नाम चैत्रः कश्चन पुमान्, कश्चन पुरुषः, सः आत्मनि स्त्रीत्वस्य अध्यारोपं कृत्वा अहं दर्शनीया स्त्री अस्मि इति मन्यते। अतः आत्मानं दर्शनीयां स्त्री मन्यते। अतः सः चैत्रः दर्शनीयमानी भवति। कथयति व्याख्याता किम्? आत्मानं यः दर्शनीयां स्त्रियं मन्यते सः दर्शनीयमानी चैत्रः इत्यन्वयः। अत्र उत्तरपदवाच्यस्य मानिनः वस्तुतः दर्शनस्त्रीभेदेऽपि आरोपित तदभेदमादाय, आरोपित तद अभेदम् आदाय, एवं खलु? किम् उक्तम्? उत्तरपदवाच्यस्य मानिनः वस्तुतः, नाम मानिनः मानी यः वर्तते उत्तरपदे, तस्य सा च पुल्लिङ्गे वर्तते। दर्शनीयस्त्रीभेदेऽपि, नाम दर्शनीयस्त्री या वर्तते तस्मात् तु भिद्यते खलु सः। कुतः? यः पुमान् अस्ति सः पुरुषः वर्तते। कुतः? आरोपित तदभेदमादाय, नाम आरोपित तस्याः अभेदम् आदाय, नाम तस्मिन् स्त्रीत्वस्य आरोपः क्रियते। केचन पुरुषाः भवन्ति खलु, तत्र नटनं तथा कुर्वन्ति। स्त्रियाः वेषं धृत्वा, स्त्रियः सर्वम् अलङ्करणादिकं सर्वं कृत्वा स्त्रीवदेव व्यवहरन्ति। न ज्ञायते एषः पुरुषः अस्ति वा, कथं वर्तते वा, अथवा केषुचित् पुरुषेषु स्त्रीत्वगुणाः अपि भवतु। अतः आरोपित तदभेदमादाय सामानाधिकरण्यं यद्यप्यस्ति, नाम प्रकृते सामानाधिकरण्यं, नाम तद् स्त्रीत्वस्य मानी यः वर्तते तत्र स्त्रीत्वस्य तत्र आरोपितत्वं, नाम अध्यारोपः तस्मिन् क्रियते इति कृत्वा अध्यारोपे सति उभयोः मध्ये सामानाधिकरण्यत्वं यद्यपि भवति, एकपदार्थवृत्तित्वं यद्यपि भवति, तथापि मानिन् शब्दस्य उत्तरपदस्य पुल्लिङ्गत्वात्, अस्तु कथञ्चित् अध्यारोपादिकं कृत्वा तस्मिन् स्त्रीत्वस्य अध्यारोपं कृत्वा सामानाधिकरण्यं तु प्रतिपादितं, परन्तु सामानाधिकरण्यम् एव पर्याप्तं नास्ति। कस्य कृते? स्त्रियाः पुंवद्भाषितपुंसकादनम् इति सूत्रस्य कृते। तत्र परतः स्त्रीलिङ्गस्थम् एव पदम् अपि अपेक्षितं, परन्तु प्रकृते तु मानी इति पुल्लिङ्गस्थं पदं वर्तते खलु। अतः तस्मिन् परे पुंवत्वं न स्यात्, पुंवत्वं न प्राप्तं। केन न प्राप्तं? स्त्रियाः पुंवद्भाषित इत्यनेन न प्राप्तम् इति अनेन तद्विधिरिति भावः। अतः क्यङ्मानिनोश्च इत्यनेन पुल्लिङ्गे मानी इति शब्दे परतः अपि तत्र दर्शनीया इत्यस्य पुंवत्वं भवति। अतः दर्शनीय मानी इति रूपं सिद्ध्यति। तर्हि दर्शनीयाम् आत्मानं दर्शनीयां मन्यते इति विग्रहः भवति। तत्र आत्मा तत् दर्शनीया मन् णिनिः, तत्र सुब्लुक उपपदसमासः दर्शनीया मानिन् इति भवति। तत्र तदेव अतोपधायाः इत्यनेन पूर्वदेव यथा अस्माभिः प्राक्तनोदाहरणेषु दृष्टं तद्वदत्रापि मकारोत्तरवर्ती यः अकारः तस्य दीर्घः भवति। अतः दर्शनीयमानिन् इति रूपं सिद्धं भवति इति शब्दः सिद्धः भवति। दर्शनीयमानिन् इत्यत्र सु प्रत्ययः भवति। तत्र सुपरतः सौ च इत्यनेन सूत्रेण दीर्घः भवति, उपधः दीर्घः भवति। दर्शनीयमानीन् सु
हल्ङ्यादिना सोर्लोपः न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारलोपः स्वामी इत्यादीनि रूपाणि यथा सिद्ध्यन्ति तद्वत् दर्शनीयमानी इति स्त्रीलिङ्गे सिद्ध्यति इति पुल्लिङ्गे सिद्ध्यन्ति। स्त्रीलिङ्गे तु अस्माभिः ङीपा दर्शनीयमानिनी इति साधितमेव इति भावः, नाम अयम् अर्थः वर्तते। अतः एवं रीत्या ज्ञङ्मानिनोश्च इत्यत्र मानिन् ग्रहणस्य चारितार्थ्यं प्रतिपाद्यते इति एतावान् विशेषः एतत् सूत्रगतः वर्तते ज्ञङ्मानिनोश्च इति। तर्हि पुंवद्भावविधायकम् इदं सूत्रम् अस्माभिः पठितम्। इतः परम् तर्हि एतावता अस्माभिः कति सूत्राणि पठितानि? तदेव स्त्रियाः पुंवद्भावितपुंसकादनम् इति सूत्रम्, तसिलादिष्वाकृत्वसुचः इति सूत्रम्, तत्रापि वार्तिकानि नाम तसिलादिप्रत्ययपरिगणनपराणि वार्तिकानि, अपि च ज्ञङ्मानिनोश्च इति सूत्रम् अधुनैव अस्माभिः पुंवद्भावविधायकम् पठितम्। इतः परम् पुंवद्भाव निषेधप्रकरणम् आरप्स्यते। सूत्रमस्ति अग्रे न कोपधायाः इति। न कोपधाय अत्र न निषेधः कृतः, न भविष्यति, न भवति, किन्न भवति, कस्य प्रसङ्गस्य अनुवर्तनमस्ति चेत् तत्र इदन्न भवति, नाम पुंवद्भावः न भवति। पुंवद्भावं वयं पठन्तः स्मः। तत्र इतः अग्रे अस्माभिः वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे, ततः स्वाङ्गात् चेतः, ततः जातेश्च इति इमानि सूत्राणि पुंवद्भावनिषेधविधायकानि पठिष्यन्ते। ततः पुनः पुंवद्विधायकं सूत्रमेकम् आगच्छति अष्टाध्याय्याम्। एतानि निषेधसूत्राणि परित्यज्य अग्रे आगच्छति एतेभ्यः निषेधविधायकेभ्यः सूत्रेभ्यः परमायाति पुंवत्कर्मधारय जातीयदेशीयेषु। तच्च सूत्रम् अस्माभिः तत्पुरुषप्रकरणे विस्तरेण पठितं भवतु। तर्हि एतावता बहुव्रीहिसमासगतः पुंवद्भावः अस्माभिः दृष्टः। अपि च तत्र बहुव्रीहिप्रसङ्गे केषुचित् प्रत्ययेषु परतः, तद्धितप्रत्ययेषु परतः अपि तत्र पुंवद्भावः अस्माभिः पठितः। क्यङ् प्रत्ययपरतः अधुनैव पुंवद्भावः पठितः। णिनि प्रत्ययपरतः अपि पुंवद्भावव्यवस्था क्यङ्मानिनोश्च इत्यनेन ज्ञाता। इदानीं पुंवद्भावस्य निषेधः आरब्धः एव वर्तते। न कोपधायाः इत्यस्मिन् सूत्रे न इति पदं यद्वर्तते तत्पदं भवति अव्ययपदम्, एवं खलु। अपि च कोपधायाः इति यत्पदं वर्तते तत्पदं कोपधा इति शब्दस्य षष्ठीविभक्तेः एकवचनं भवति, एवं किल। तत्रोच्यते कोपधायाः इत्यत्र विग्रहः अस्ति द्रष्टव्यः। किं कथयति? क उपधा यस्याः अथवा ककारः उपधा यस्याः सा कोपधा तस्याः कोपधायाः इति, एवं खलु। तर्हि कुतः स्त्रीलिङ्गे आश्रितम् इति चेत् स्त्रीलिङ्गे एव सः शब्दः भवति। कः? कोपधः शब्दः। अतः स्त्रीलिङ्गे विद्यमानस्य कोपधः इति शब्दस्य पुंवत्वं न भवति खलु। तत्र सूत्रार्थः कृतः मूले किं? कोपधायाः स्त्रियाः न पुंवत्, स्त्रियाः पुंवद्भाषित इत्यस्य अनुवर्तनेन तल्लभ्यते। स्त्रियाः पुंवद्भाषितपुंसकादनोम् उत्तरपदे एतावत् तत्र अनुवृत्तिवशात् लभ्यते प्रकृते। अतः तत्र कोपधायाः तत्र नाम कोपधायाः स्त्रियाः न पुंवत् भवति, नाम तादृशः शब्दः तत्र पूर्वपदे विद्यमानः यः स्त्रीलिङ्गे भवति, यस्य च उपधावर्णः
क इति वर्णः भवति। वयं जानीमः अलोन्त्यात् पूर्व उपधा, अन्त्यात् अलः पूर्वं यः भवति सः उपधा इति संज्ञां भजते। स च क वर्णः यदि अस्ति तर्हि स्त्रियाः पुंवत् इत्यनेन क्रियमाणः पुंवद्भावः तस्य न भवति इत्यर्थः। तत्र कथ्यते किं पाचिका भार्य इति उदाह्रियते। कथं पाचिका भार्य इत्यत्र पाचिका भार्या यस्य इति विग्रहः क्रियते। बहुव्रीहि खलु, अतः तदेव अनेकमन्यपदार्थे इत्यनेन समासः प्रातिपदिकसंज्ञा सुलुक् तत्र पाचिका भार्या इति लभ्यते। तत्र भार्या इत्यस्य तु ह्रस्वविधानं भवति केन गोस्त्रियोरुपसर्जनस्य इत्यनेन पाचिका भार्य इति लभ्यते। ततः परं तत्र कथयति अग्रे किं नाम पाचिका इत्यस्य कथं निर्माणं जातं कथयति पचोणुल् पच धातुः डुपचष्पाके इति यः धातुः ततः णुल् प्रत्ययः भवति। पच वु णुल् णित् इति कृत्वा अतुपधायाः इत्यनेन पच इत्यत्र पकारोत्तरवर्ति अकारस्य दीर्घः भवति। पाच वु वु इत्यस्य अकादेशः भवति योर्णाकौ इत्यनेन पाच अक पाचक इति सिद्ध्यति इत्यर्थः। तत्र पाचक शब्दात् कथयति अग्रे अकादेशटाबत्वानि नाम तत्र पाचक शब्दात् तत्र टाप् प्रत्ययः भवति। पाचक टाप् इत्यवस्थायां तत्र प्रत्ययस्थात् कालपूर्वस्यात् इदाप्यसुभः इत्यनेन ककारात् पूर्वं विद्यमानस्य चकारोत्तरवर्ति अकारस्य इकारः भवति। पाचिका इति रूपं सिद्ध्यति। अतः पाचिका भार्य इत्यत्र पाचिका इत्यस्य स्त्रियाः पुंवद्भाषितपुंसकादनुसमानाधिकरण इत्यनेन सूत्रेण पुंवत्वं प्राप्यते। यदि पुंवत्वं स्यात् तर्हि तो पाचक भार्यः इति अनिष्टः प्रयोगः स्यात्, परन्तु प्रयोगस्तु अपेक्षितः पाचिका भार्यः इत्येव। अतः तत्र पाचिका इत्यस्य शब्दस्य कोपधत्वात् तत्र अन्त्यः अल् अस्ति आकारः, उपधावर्णः वर्तते ककारः, अतः कोपधः अयं शब्दः वर्तते। नाम एषा पाचिका कोपधा वर्तते। अतः अस्याः पाचिकायाः कोपधायाः तत्र पुंवद्भावः नकोपधायाः इत्यनेन सूत्रेण भवति। अतः तत्र कथयति अग्रे पुंवत्व निषेधः पुंवत्वे टाबित्वयोर्निवृत्तिः स्यात्। यदि पुंवत्वं क्रियेत तर्हि तु टाप् अपि च तत्र तथा चेत् तर्हि तत्र पाचकभार्यः इति अनिष्टता स्यात्, परन्तु प्रयोगस्तु अपेक्षितः पाचिकाभार्यः इति। समीचीनम्। अस्तु, अग्रिमम् उदाहरणं किं दत्तम् ग्रन्थकारेण? रसिका भार्यः। रसः अस्य अस्ति इति रसिका इति शब्दस्य निर्माणं ज्ञापयति। नाम रसिका इति कथं सिद्ध्यति? रसः अस्याः अस्ति इति रसिका। कथं? रसशब्दात् तत्र अत इनि ठनौ इत्यनेन सूत्रेण मतुवर्थे ठन् इति प्रत्ययः क्रियते। किमायाति? रस ठन्, ठस्येकः, ठ स्थाने इकादेशः, रस इक, भत्वात् अकारलोपः, सकारोत्तरवर्ति अकारलोपः, रसिका इति सिद्ध्यति। रसिक इति शब्दात् टाप् इत्वं रसिका इति सिद्ध्यति। तर्हि रसिका भार्या यस्य सः रसिका भार्य इत्यवस्थायां स्त्रियाः पुंवद्भाषित इत्यनेन प्राप्तः यः पुंवद्भावः तस्य पुंवद्भावस्य नकोपधायाः इत्यनेन निषेधः क्रियते। कुतः? यतः रसिका इत्यपि कोपधा वर्तते, अतः अस्याः कोपधायाः पुंवद्भावः न भवति। अतः रसिका भार्यः इत्येव भवति। पुंवत्वे तु टापो निवृत्तिः स्यात्। नाम पुंवत्वं यदि स्यात् तर्हि टापः निवर्तेत। टापः निवृत्तः यदि तर्हि टापं निमित्तीकृत्य तत्र आगतम् इत्वम् अपि निवर्त्स्यति। अतः तत्र किं रसिकभार्यः इति भवति। तत्तु नापेक्षितम्, अपेक्षितं तु रसिकाभार्य इत्येव। अतः तत्र
एवं रीत्या नकोपधायाः इत्यनेन तत्र निषेधः अवगन्तव्यः इत्यर्थः। एवं खलु। अग्रिमम् उदाहरणं ददाति किम्? मद्रिकायते इति। मद्रिकायते किं तस्य अर्थः कः अथवा कथम् अत्र पुंवद्भावनिषेधः इति चेत् तत्सर्वं द्रष्टव्यम्। मद्राख्ये देशविशेषे भवा नाम मद्राख्ये इत्यस्मिन् देशे या भवति सा का मद्रिका। यद् अद्यतन युगे अद्यतनकाले चेन्नै इत्युच्यते अथवा किञ्चित् कालात् पूर्वं मद्रास् इति उच्यते स्म। अतः तत्र मद्राख्ये देशविशेषे या भवा या तत्र भवति सा मद्रिका भवति। कुतः? तत्र मद्रशब्दात् मद्रवृद्योः कन् अग्रे पठिष्यते। कन् प्रत्ययः भवति भवार्थे। अतः मद्र का इति आयाति। टाप् अदन्तत्वा टाप् इत्थं प्रत्ययस्थात् कात् इत्यनेन मद्रिका इति लभ्यते। अतः मद्रिका इति शब्दात् मद्रिका इव आचरति या काचित् या मद्रदेशे न भवति सा मद्रिकायते नाम एषा महाराष्ट्रदेशीया तथा तस्याः व्यवहारः अस्ति आचरणं वर्तते मद्रिका इव एषा आचरति इति कथयितुं वयं तत्र मद्रिकायते इति कथयामः। तर्हि मद्रिका इव आचरति इत्यस्मिन् अर्थे यथा पूर्वं तत्र पूर्वं तु अस्माभिः कर्तुः किंसलोपश्च इत्यत्रैव खलु उपमानादाचारे इत्यनेन तत्र आचारे गम्यमाने किं प्रत्ययः पठितः क्व यथा एतायते इत्यत्र यथा श्येतायते इत्यत्र एनीव आचरति एतायते श्येनीव आचरति श्येतायते तद्वदेव अत्रापि मद्रिका मद्रिकेव आचरति मद्रिका इव आचरति इति इत्यस्मिन् अर्थे मद्रिका इति अस्मात् शब्दात् कर्तुः क्यङ्सलोपश्च इत्यनेन सूत्रेण क्यङ् प्रत्ययः आचारार्थे विधीयते। तत्र उपमानार्थे गम्यमाने कुतः उपमानाच्च इति अनुवर्तते इति सर्वम् अस्माभिः पूर्वं पठितम्। विशेषेण तु कृत्सु पठिष्यते अग्रे भवतु। तर्हि मद्रिका या इत्यवस्थायां तत्र क्यङ्मानिनोश्च इत्यनेन पुंवद्भावः प्राप्तः यथा एतायते इत्यत्र पुंवद्भावः कृतः अतः एव एनी इति न श्रूयते तत्र एत इत्येव श्रूयते। श्येतायते इत्यत्र पुंवद्भावः यतः क्रियते कृतः तत्र श्येनी इति न श्रूयते श्येत इति श्रूयते पुंवद्भाव विधानेन। तर्हि तादृश एव पुंवद्भावः प्रकृतेऽपि प्राप्तः कुतः क्यङि परतः क्यङ्मानिनोश्च इत्यस्य प्रवृत्ति तत्र जायते। अतः इति पुंवत्वं प्राप्तम् इह निषिध्यते तत् पुंवत्वं यत् प्राप्तं तस्य निषेधः भवति। अतः कुतः केन भवति नकोपधायाः इत्यनेन भवति। कुतः मद्रिका इति कोपधः वर्तते तस्याः अपि उपधावर्णः ककारः वर्तते अतः नकोपधायाः इति निषेधसामर्थ्यात् मद्रिकायते इत्येव भवति। यदि तु पुंवत्वं स्यात् तर्हि टापः निवृत्तिः स्यात् मद्रायते इति अनिष्टप्रयोगः स्यात् इति अर्थः। मद्रायते इति न मद्रकायते इति मद्रकायते इति प्रयोगः स्यात् टापः निवृत्तिः स्यात् इत्वस्यापि प्रवृत्तिः स्यात्। पुंसि तु मद्रकायते इति शक्यते तत्र तु क्लेशः नास्ति। मद्रक इव आचरति मद्रकायते परन्तु स्त्रियां तु मद्रिकायते इत्येव अपेक्षितम् इति अर्थः। अतः नकोपधायाः इत्यनेन पुंवद्भावस्य निषेधः प्रकृते अवगन्तव्यः। एवं खलु इति क्यङि परतः पुंवद्भावनिषेधस्य उदाहरणं दत्तम्। इदानीं तदेव मानिन् शब्दे परतः मानिनी शब्दे परतः पुंवद्भावनिषेधस्य उदाहरणं दीयमानं वर्तते मूले एव मद्रिका मानिनी इति। मद्रिकां मन्यते इत्यर्थे तदेव यथा अस्माभिः तत्र आत्मानं मद्रिकां मन्यते इति वा विग्रहः अत्र स्वीकर्तुं शक्नुमः अथवा
स्वभिन्नां काञ्चित् दर्शनीया किं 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 स्वभिन्नां काञ्चित् मद्रिकां मन्यते इत्यपि वयं स्वीकर्तुं शक्नुमः। यतः उभयविध विग्रहे सति अपि तत्र आत्मानमेव मद्रिकां मन्यते यदि तर्हि तु तत्र स्त्रिया पुंवद्भाषित्यनेन पुंवद्भावः प्राप्तः भवति। स्वभिन्नां मद्रिकां मन्यते इति यदि तर्हि क्यङ्मानिनोश्च इत्यनेन पुंवद्भावः प्राप्तः भवति। अतः उभयविधे अपि तत्र अर्थे स्वीकारे तत्र कथयति मद्रिकां मन्यते इत्यर्थे मनश्चेति णिनिः उपपदसमासः यथा पूर्वं सर्वं पठितं तद्वदेव। इहापि क्यङ्मानिनोश्च इति पुंवत्वं प्राप्तं निषिध्यते इति एवं खलु। क्यङ्मानिनोश्च मानिनि यथा प्राक्तनोदाहरणेषु दृष्टं दर्शनीयमानिनि इत्यादिषु पुंवद्भावः कृतः अतः दर्शनीया इत्यस्य दर्शनीय इति जातं खलु। तद्वद् प्रकृतेऽपि तदेव मद्रिकां मन्यते इत्यत्रापि मद्रिका इत्यस्य पुंवत्वे सति तर्हि तत्र मद्रकमानिनी इति अनिष्टः प्रयोगः स्यात्। परन्तु प्रयोगः कः अपेक्षितः? मद्रिकामानिनी इत्येव प्रयोगः अपेक्षितः। मद्रिकामानिनी इत्यत्र पुंवद्भावः यथा न स्यात् तदर्थम् अपि च क्यङ्मानिनोश्चित्यनेन प्राप्तः पुंवद्भावः यः अस्ति सः तस्य पुंवद्भावस्य प्रकृते निषेधः क्रियते। अतः कुतः केन क्रियते? न कोपधायाः इत्यनेन क्रियते। कुतः क्रियते? यतः मद्रिका इति कोपधा वर्तते अतः क्रियते। एवं खलु कथयति उभयत्रापि पुंवत्वे टाबित्वयोः निवृत्तिः स्यात् इति। कुत्र उभयत्र नाम क्व? तद् मद्रिकायते इत्यत्र अपि च मद्रिकामानिनि इत्यत्र च अथवा उभयत्रापि इत्यनेन तद् अवगन्तुं शक्यते। नाम आत्मानमेव मद्रिकां मन्यते तत्र वा अथवा स्वभिन्नां मद्रिकां मन्यते इत्यत्र वा इति उभयत्रापि पुंवत्वे टाब् निवृत्तिः स्यात्। टाब् निवृत्तौ सति तु मद्रकमानिनी इति अनिष्टप्रयोगः स्यात् दर्शनीयमानिनी इतिवत्। परन्तु दर्शनीयमानिनी इति तु इष्टः, सः प्रयोगस्तु इष्टः, अत एव तत्र क्यङ्मानिनोश्च इत्यस्य प्रवृत्तिः भवति। परन्तु सः इष्टः कुतः? तत्र तदे नकोपधायाः इत्यस्य अप्रवृत्तिः कुतः? दर्शनीया इत्यस्य शब्दस्य कोपधत्वं नास्ति, मद्रिका इत्यस्य कोपधत्वम् अस्ति। अतः प्रकृते पुंवद्भावः न भवति, तस्य निषेधः एव भवति इत्यर्थः। एवं खलु। तर्हि एतावता अस्माभिः नकोपधायाः इति निषेधस्य उदाहरणानि सर्वाणि अपि दृष्टानि। अधुना अग्रे अत्र किञ्चन वार्तिकं पठ्यते। वार्तिकम् इत्थं वर्तते। किं? कोपध प्रतिषेधे तद्धित उग्रहणम् इति। तत्र वार्तिकस्य पदच्छेदं पश्यन्तु। निषेध सन्दर्भे कश्चन नियमः क्रियमाणः वर्तते वार्तिकेन। यथा तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र रुल्रुवर्णयोर्मिधः सावर्ण्यं वाच्यम् इत्यनेन किञ्चन नियमनं क्रियते। तद्वदत्रापि किमुच्यते? तन्नियमे एतन्नियमे तु भेदः वर्तते। परन्तु तदेव वार्तिकस्य लक्षणं नाम तदेव उक्तानुक्तदुरुक्तानां चित्ता यत्र प्रवर्तते तच्छास्त्रं वार्तिकमाहुः वार्तिकज्ञाः विचक्षणाः इति वयम् असकृत शृण्वन्तः स्मः, जानीमः, पठामश्च। अतः प्रकृतेऽपि कश्चन विषयः विशेषेण वक्तव्यः अस्ति, यः सूत्रे नास्ति, अतः तं विषयं कथयति। कोपध प्रतिषेधे नाम कोपधस्य प्रतिषेधः कोपध प्रतिषेधः। तस्मिन् कोपध प्रतिषेधे नाम स्त्रीलिङ्गे विद्यमाने कोपध शब्दस्य पुंवद्भाव प्राप्तेः यः प्रतिषेधः उच्यमानः वर्तते केन? नकोपधायाः इत्यनेन। तस्मिन् प्रतिषेधे तद्धित उग्रहणं कर्तव्यम्। अर्थात सूत्रम् एवं पठनीयम्। कथं पठनीयम्? व्याख्याता कथयति न तद्धित उकोपधायाः इति। नाम तद्धित उकोपधायाः इति सूत्रं कर्तव्यम्। नकोपधायाः इति सूत्रितं किल,
तथा न तद्धित वुकोपधायाः इति तत्र ग्रहणं कर्तव्यम्। वार्तिके तद्धित वुग्रहणम् इति द्वितीयं पदं वर्तते खलु। वोः ग्रहणं वुग्रहणं तद् अपि ततः अपि पूर्वम् एवं कर्तव्य। तद्धितस्य वुः तद्धित वुः तत्र तद्धितस्य वुः तद्धित वुः तद्धित वोः ग्रहणं तद्धित वुग्रहणम् इति सूत्रं पठनीयम् इति यावत् इति। कः अर्थः आयाति तर्हि तादृशसूत्रस्य इति चेत् कथयति अग्रे। तद्धित सम्बन्धी वू सम्बन्धी च यः ककारः तर्हि तु मया तथा सम्यक् विग्रहः न कृतः। मया किमुक्तं तद्धित वुग्रहणस्य इत्यस्य विग्रहः कथं कृतः। तद्धितस्य वुः तद्धित वुः न न न न न न न न न तथा न। तद्धितश्च वुश्च तद्धित वू तयोः तद्धित वोः तद्धित वोः ग्रहणं तद्धित वुग्रहणम् इति। अत्र पाठे ग्रणम् इति जातं वर्तते। तद्धित वुग्रणं तत्र हकारं योजयन्तु। अन्यत्र पुस्तके तु सम्यक् पाठः स्यादपि। अस्तु तद्धित वुग्रहणम् अत एव एतादृशवार्तिकार्थः उच्यमानः वर्तते। किं पश्यन्तु तद्धित सम्बन्धी वु सम्बन्धी च तद्धितस्य वु इति न परन्तु तद्धितः अपि च वु इति। तर्हि अयम् अर्थः आयाति वार्तिकस्य। तद्धित सम्बन्धी वु सम्बन्धी च यः ककारः नाम यः ककारः तद्धित सम्बन्धी वर्तते अपि च यः वु सम्बन्धी वर्तते। वु नाम तदेव णुल् इत्यादयः ये भवन्ति। णुलः यः लब्धः ककारः सः। तदुपधायाः स्त्रियाः न पुंवत्वम् इति फलति। नाम एतादृशः अर्थः कर्तव्यः। तर्हि आहत्य वार्तिकद्वारा कः अर्थः इदानीं सूत्रस्य ज्ञायते कस्य न कोपधायाः इत्यस्य। नाम तादृश्याः एव कोपधायाः तत्र पुंवत्वस्य निषेधः वक्तव्यः। यस्यां कोपधायां ककारः तद्धितसम्बन्धः भवति तद्धितसम्बद्धः भवति नाम तद्धित प्रत्यय कारणात् सः तत्र ककारः आगतः स्यात्। अपि च वु सम्बन्धी अपि सः भवतु। नाम वु इति णुल् इति भवति खलु तस्य स्थाने वयम् अकादेशं कुर्मः। अतः वु सम्बन्धी च सः भवतु यः ककारः। तदुपधायाः स्त्रियाः न पुंवत्वम् नाम तादृश उपधायाः स्त्रियाः पुंवत्वं न भवति इति फलति इति अर्थः आयाति। मद्रिकायते इति तद्धित कोपधोदाहरणम् एवं खलु। तत्र उदाहरणानि यानि पठितानि एव अस्माभिः तत्र तद्धित कोपद नाम मद्रिका इत्यत्र तदेव मद्रवृज्योः कन् इत्यनेन यः मद्रशब्दात् क प्रत्ययः कृतः कन् प्रत्ययः कृतः सः कन् तद्धित प्रत्ययः वर्तते। अतः तद्धित सम्बन्धिनः ककारस्य अथवा तद्धित सम्बन्धिन्याः कोपधायाः उदाहरणं तत्र पुंवतु निषेधस्य उदाहरणं दृष्टमेव मद्रिकायते इति। पाचिक अग्रे कथित पाचिका भार्यः इति तु वुसम्बन्धि कोपदोदाहरणं। पाचिका भार्य इति तु तदेव वु णुल् कृतः णुलः यः वु तस्य यः अकादेशः यः कृतः ततः लब्धः सः ककारः वर्तते। तद्धित तर्हि किमर्थम् इदं वचनं वक्तव्यं किं तद्धित वुग्रहणं कर्तव्यम् इति चेत् तत्र उच्यते। नाम एतद् वचनं किमर्थं कर्तव्यम् इति चेत् तत्र कथ्यते नाम यत्र आदौ तु इदम् अवगन्तव्यं यत्र कोपधा तद्धितसम्बद्धा नास्ति एवं खलु। अपि च यत्र सा कोपधा णुलः सकाशात् न लब्धा वर्तते णुल् भिन्ना कोपधा सा वर्तते अपि च तद्धितसम्बद्धा न वर्तते तत्र तु पुंवद्भावः न भवति। एवं वा तर्हि किं तत् स्थलं यत्र कोपधा सा स्त्री अथवा कोपधं तद् स्त्रीलिङ्गे विद्यमानं पदं यत्र तद्धितात् भिन्नः ककारः अस्ति नाम तद्धितसम्बद्धः नास्ति अपि च भूसम्बद्धः नास्ति तत् स्थलं किं तत् कथयति। किं तस्य नाम अस्य वार्तिकस्य प्रयोजनं कथयति। नेह क्व न पाका भार्या यस्य सः
पाकभार्यः इति। पाका इत्यत्र विद्यमानः यः ककारः वर्तते सः ककारः न तु तद्धितसम्बद्धः वर्तते, नाम केनचित् तद्धितसूत्रेण सः न विहितः वर्तते, न च सः णुलः अकादेशात् परं लब्धः वर्तते सः ककारः। अतः तत्र पुंवत्तु निषेधः न भवति। पुंवत्तु निषेधो न भवति, पुंवत् भावः प्रवर्तते एव। पाकाभार्या यस्य सः पाकभार्यः इति प्रयोगः भवति इति। तर्हि सः ककारः कथं लभ्यते इति तत्र उच्यते, तत्र कथ्यते। उणादिषु एकं सूत्रं पठ्यते, किम्? अर्भकपृथुकपाका वयसि इत्युणादिषु कप्रत्ययान्तः निपातितः। कः? पाकशब्दः उणादिषु कप्रत्ययान्तत्वेन निपात्यते सः। पा इति धातोः कप्रत्ययान्तत्वेन सः निपात्यते। तस्य च तत्र अर्थः क्रियते क्षीरपाः, नाम क्षीरं पिबति या सा पाका। क्षीरपाः सा या भवति, यस्य भार्या भवति सा पाका इति भवति इति तद्धितेषु तत्र व्याख्यानादिषु उणादिषु तत्र व्याख्यानादिषु वयं पठिष्यामः। अग्रे कृतप्रकरणे एव पठिष्यामः। अतः अत्र विद्यमानः यः क अस्ति, पाक इत्यत्र विद्यमानः यः क प्रत्ययः वर्तते सः तु निपातितः वर्तते। अग्रे कथयति अयं तद्धितस्य उप्रत्ययस्य वा न ककारः इति नात्र पुंवत्वनिषेधः इति भावः। अत्र विद्यमानः यः ककारः वर्तते सः न तु तद्धितः वर्तते न च वु इत्यस्य वर्तते, सः तु उणादिनिष्पन्नः ककारः वर्तते। अतः तत्र पुंवद्भावस्य निषेधः, तत्र कोपधत्वे सत्यपि पाका इत्यस्य कोपधायां सत्यामपि पुंवद्भावनिषेधः न भवति वार्तिकपरिगणनसामर्थ्यात्। वार्तिके तत्र तद्धित उग्रहणं कर्तव्यं सूत्रे इति वचनसामर्थ्यात्। अतः पाकभार्यः इत्येव भवति, पाकभार्यः इति तु न भवति इति। एतावान् विषयः पुंवद्भावनिषेधस्य प्रथमे सूत्रे वर्तते नकोपधायाः इत्यत्र। इतः अग्रिमाणि निषेधानि वयम् अग्रिमप्रकरणे अग्रिमपाठे पठिष्यामः। अद्यतनपाठस्य अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।